ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु प्रागिवीयप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 14 पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे सर्वादौ तावत् तत्र सूत्रम् अस्माभिः यत् पठितं तद्धि आसीत्। सर्वादौ सूत्रं न पठितं, वार्तिकं पठितं। वार्तिकं हि इत्थं पठितं, तत्र एकाक्षरपूर्वपदानाम् उत्तरपदलोपो वक्तव्यः इति। तत्र तादृश समस्तशब्दाः येषां पूर्वपदस्य मध्ये एकमेव अक्षरं स्यात्, एवं खलु, नाम स्वराक्षरम् एकमेव स्यात् इति तद्विषये तत्र स्पष्टता कृता। तयोः तदेव उत्तरपदलोपः वक्तव्यः इति वार्तिकस्य अर्थः दृष्टः। वागाशीर्दत्तः वाचिकः इति तत्र उदाहरणं साधितं। वाचिकः इति उदाहरणं व्याख्यायां तत्र पूर्वोत्तरपक्ष उपस्थापनरीत्या अत्र विचारः अस्माभिः विस्तरेण कृतः। ततश्च तत्र षडिकः इति रूपं तर्हि कथं स्यात् इति पृष्टम्। इत्यत् षष्ठाजादिवचनात् सिद्धम् इति तत्र उक्तं। नाम शशशब्दस्य पूर्वपदत्व ठाजादौ इति सूत्रसिद्धः। द्वितीयात् अचः ऊर्ध्वस्य लोपः भवति, न तु अयम् उत्तरपदलोपः। नाम तत्र उत्तरपदलोपः नास्ति। उत्तरपदलोपः यदि स्यात् तर्हि तु शशिकः इति किमपि वाचिकः इति वत् साधनीयः स्यात् इति अस्माभिः तत्र पठितम्। ततः शेवलसुपरिविशालवरुणार्यमादिनां तृतीयात् इति सूत्रम् अस्माभिः पठितं। तस्य सूत्रस्य अर्थः दृष्टः। येषां मनुष्यनाम्नां ठाजादौ परे तृतीयादच ऊर्ध्वं लोपः स्यात् इति। तत्र उक्तं पूर्वस्यापवादः इति। इतः प्राक्तनं यत् सूत्रं वर्तते तस्य अपवादः। तेन तु द्वितीयात् अचः ऊर्ध्वस्य लोपः क्रियते स्म, परन्तु अत्र तु तृतीयात् अचः लोपः अस्माभिः दृष्टः। अनुकम्पितः शेवलदत्तः इत्यस्मिन् अर्थे तत्र शेवलिकः, शेवलीयः, शेवलिलः इति त्रीणि उदाहरणानि दृष्टानि। एवमेव सुपरिशब्दादपि सुपरिकः, विशलिकः, वरुणिकः, अर्यमिकः इति इमानि उदाहरणानि अन्यानि अपि तत्र दृष्टानि। नाम सुपरि विषये अपि त्रीणि उदाहरणानि भवन्ति, विशालप्रसङ्गे अपि त्रीणि उदाहरणानि भवन्ति, वरुणशब्दप्रसङ्गे अपि त्रीणि उदाहरणानि भवन्ति इति। अर्यमन् शब्दविषये अपि नाम तत्र सर्वत्रापि अत्र दत्तशब्दस्य लोपे सति एतेषु प्रत्ययेषु परेषु इमानि उदाहरणानि सिद्ध्यन्ति इति भावः। ततः अजिनान्तस्योत्तरपदलोपश्च इति सूत्रम् अस्माभिः अग्रे पठितम्। अजिनान्तात् मनुष्यनाम्नः अनुकम्पायां कन् प्रत्ययः भवति इति तस्य अर्थः दृष्टः। तस्य च उत्तरपदलोपः इति तत्र विचारितम्। अनुकम्पितः व्याघ्राजिनः व्याघ्रकः सिंहकः इति तत्र रूपद्वयं पठितम्। नाम अजिनशब्दस्य अत्र लोपः भवति तावदेव। ततः अल्पे इति सूत्रं पठितम् अस्माभिः। तस्य अर्थः दृष्टः यत् अल्पत्वविशिष्टे वर्तमानात् यथाविहितं प्रत्ययाः स्युः इति।
तत्र उदाहरणम् अल्पं तैलं तैलकम् इति साधितम्। अन्यानि अपि अत्र उदाहरणानि भवन्ति, नाम सर्वकम्, उच्चकैः, पचतकी इत्यादीनि अपि अत्र उदाहरणत्वेन स्वीकर्तुं शक्यानि इति च तत्र अस्माभिः पठितम्। ततः तत्र व्याख्यायां, नाम गतपाठस्य अन्ते व्याख्यायाः इमाः पङ्क्तयः अस्माभिः पठिताः। अल्पे अल्पत्वविशिष्टे वर्तमानात् यथाविहितं प्रत्ययाः स्युः। तैलकमिति सर्वकम्, उच्चकैः, पचतकीत्याद्यप्युदाहार्यम् इति। एतावान् विषयः अस्माभिः तत्र प्रागिवीयप्रकरणस्य 14 पाठे पठितः। अधुना तावत् तद्धितेषु प्रागिवीयप्रकरणस्यास्य अस्माकं क्रमे 15 पाठः तत्र भवति आरब्धः। एवं किल? अस्मिन् 15 पाठे अस्माभिः सर्वादौ तत्र पठनीयं वर्तते ह्रस्वे इति सूत्रम्। ह्रस्वे इति सप्तम्यन्तं सूत्रं भवति। एकमेव पदमस्मिन् सूत्रे वर्तते, सप्तम्यन्तं च इदं पदं भवति। कः अस्य अर्थः इति चेत्, नाम अर्थज्ञानाय वस्तुतः किं किम् अनुवर्तते इत्यपि द्रष्टव्यं। वस्तुतः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च, अपि च प्रकरणानुरोधेन येषाम् अधिकाराणां सम्बन्धः वर्तते, प्रत्ययानां वा सम्बन्धः वर्तते, तेऽपि अनुवर्तन्ते एव। सूत्रार्थः उच्यते ह्रस्वत्वविशिष्टे वर्तमानात् यथाविहितं प्रत्ययाः स्युः इत्यर्थः। नाम ह्रस्वत्वार्थे विद्यमानं यत् प्रातिपदिकं वर्तते, तस्मात् प्रातिपदिकात् यथाविहितं, नाम ये केऽपि प्रत्ययाः एतावता बोधिताः वर्तन्ते पूर्वं, ते भवन्ति इति सूत्रस्य अर्थो भवति। इदानीं पूर्वं तु अल्पे इति पठितम्, अधुना ह्रस्वे इति पठ्यमानं वर्तते। तर्हि अल्पे ह्रस्वे इत्यनयोः भेदः कः इति पृच्छ्यते। इति चेत् कथयति, अल्पत्वं महत्त्वप्रतिद्वन्द्वी। नाम अल्पत्वं यद् भवति तद् महत्त्वस्य प्रतिद्वन्द्वी भवति, अथवा महत्त्वस्य विपरीतं भवति। एवं खलु? ह्रस्वत्वं तु दीर्घत्वप्रतिद्वन्द्वी इति भेदः, वा न वा? ह्रस्वत्वं दीर्घत्वस्य प्रतिद्वन्द्वी भवति इति अनयोः द्वयोः अपि भेदः वर्तते। नाम कश्चन सूक्ष्मः भेदः वर्तते, परन्तु चिन्तनेन एव सः भेदः ज्ञातुं शक्यः इति। अतः तत्र उदाह्रियते ह्रस्वः वृक्षः वृक्षकः इति। नाम यः वृक्षः ह्रस्वः भवति, उन्नतः न भवति, अथवा दीर्घः न भवति, तादृशः सः वृक्षः तत्र वृक्षकः इत्युच्यते। प्रकृते वृक्ष इति शब्दः भवति, तस्मात् कप्रत्यये सति वृक्षकः इति उदाहरणं तत्र सिद्धं भवति। सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीम् अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। अग्रे सूत्रं वर्तते एवं, संज्ञायाङ्कन् इत्यस्ति। संज्ञायाम् इति सप्तमी विभक्तेः एकवचनान्तं भवति।
कन् इति तु प्रथमान्तं भवति। समीचीनं। मूले सूत्रार्थः उक्तः। ह्रस्वहेतुका या संज्ञा, ह्रस्वः हेतुः वर्तते यस्याः सा ह्रस्वहेतुका, एवं खलु। या संज्ञा भवति तस्यां गम्यमानायां कन् भवति, पूर्वस्यापवादः। इत्युच्यते। नाम अत्र कन् एव अपेक्षितः। नाम ह्रस्वार्थे विद्यमानं यत् प्रातिपदिकं तस्मात् कन् प्रत्ययः भवति। संज्ञा यदि गम्यमाना भवति तर्हि इति भावः। उदाह्रियते वंशकः इति। नाम तत्र वृक्षविशेषः एव, परन्तु संज्ञा अस्ति। तदेव व्याख्याता कथयति। ह्रस्वस्य वेणुजातिविशेषस्य नाम, नाम एकः वंशवृक्षः भवति, अतीव उन्नतः भवति, एवं खलु। सः एव वंशवृक्षः अस्माभिः अवलोक्यते लोके। सः तथा दीर्घः न भवति, ह्रस्वः भवति, दीर्घः न भवति। तस्य एकः स्तरः भवति, तं स्तरं यावदेव सः वृक्षः दीर्घत्वं प्राप्नोति। ततः अनन्तरं तस्य वृद्धिरेव न भवति। तस्य नाम वर्तते, तस्य काचित् संज्ञा वर्तते, वंशकः इत्येव लोके व्यवह्रियते। अतः तत्र कन् प्रत्ययः भवति, कप् प्रत्ययः न भवति इति। कनि सति नित्करणाश्रयम् आदाय स्वरे कश्चन विशेषः अत्र भवितुम् अर्हति। मूले तु नोक्तः, न च तत्र टीकाकर्त्रा अपि उच्यमानं वर्तते। अस्तु, द्रक्ष्यामः। अग्रे कथयति। द्वितीयमपि उदाहरणं वर्तते खलु, वेणुकः इति। ह्रस्वो वेणुः इति विग्रहे सति वेणुशब्दात् कनि सति वेणुकः इति रूपं सिद्धं भवति। तदेव, यः ह्रस्वः वेणुः वर्तते तस्य संज्ञा एषा भवति, वेणुकः अथवा वंशकः। एवं रीत्या संज्ञाद्वयमिदं प्रसिद्धं श्रूयते। अतः अत्र विशेषेण कन् एव उच्यते इति। एवं किल। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीम् अग्रिमम् अत्र सूत्रं वर्तते पठनीयम्। अग्रे सूत्रम् अस्ति कुटीशमीशुण्डाभ्योरः इत्यस्ति। सूत्रस्य पदच्छेदः द्रष्टव्यः। कुटीशमीशुण्डाभ्यः इति एकं पदं वर्तते अत्र, प्रथमं पदं पञ्चम्यन्तं च वर्तते। रः इति द्वितीयं पदम्, इदं पदं तु प्रथमान्तं वर्तते, प्रथमाविभक्तेः एकवचनान्तं वर्तते। समीचीनं। तत्र उदाह्रियते, नाम सूत्रार्थः अपि द्रष्टव्यः वर्तते। ततः पूर्वम्, उदाहरणात् पूर्वं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च ह्रस्वे इत्यपि अनुवर्तते इति इमानि पदानि अत्र अनुवर्तन्ते। तत्र कथयति व्याख्याता, ह्रस्व इत्येव। मूले तु उदाहरणेन एव सूत्रार्थः वस्तुतः ज्ञातव्यः भवेत्, परन्तु स्पष्टतार्थम् अमुना ग्रन्थकारेण उच्यमानं वर्तते, नाम व्याख्याग्रन्थकारेण। नाम ह्रस्वार्थे गम्यमाने एव, तर्हि किम्
अर्थात् ह्रस्वार्थः यदा गम्यमानः भवति तस्मिन् ह्रस्वार्थे विद्यमानाय कुटी, शमी अथवा शुण्डा एतेभ्यः शब्देभ्यः तादृशह्रस्वापन्नार्थे स्वार्थे रप्रत्ययः भवति, र इति प्रत्ययः भवति इति भावः। समीचीनम्। उदाह्रियते कुटीर इति। कुटीर इति शब्दः तत्र सिद्धो भवति। तत्र ह्रस्वाकुटी इति विग्रहः क्रियते। कुटीशमीशुण्डाभ्योरः इत्यनेन ह्रस्वार्थे रप्रत्ययः विधीयते। कुटीर विभक्तिकार्यादिकं कृत्वा कुटीरः इति रूपं तत्र सिद्धं भवति। एवं किल। ततः शमीरः इत्यपि अग्रिमम् उदाहरणं दत्तं। ह्रस्वा शमी इत्यस्मिन् अर्थे शमी इत्यस्मात् रप्रत्ययः सति शमीरः इति सिद्ध्यति। तथा शुण्डारः इत्युच्यते। ह्रस्वा शुण्डा अर्थात् गजस्य अग्रे बृहद्नासिकाकारकम् अङ्गं किञ्चन। तर्हि अत्रापि शुण्डा नाम अत्र शुण्डा इति स्वीकृतश्चेत् विग्रहः कथम्? एवं किल। अतः ह्रस्वा शुण्डा इति विग्रहः कर्तव्यं। तर्हि शुण्डा इत्यस्मात् रप्रत्ययः भवति। ततश्च ह्रस्वा शमी शुण्डा च इत्यर्थः। अतः शुण्डा इति रूपं तत्र सिद्धं भवति इति तदेव कथयन्नस्ति व्याख्याता अग्रे। एवं शमीरः शुण्डारः इत्यपि नाम ह्रस्वा शमी शुण्डा च इति एतद्रूपद्वयमपि अत्र सिद्धं भवति। नाम शुण्डारः शमीरः इति रूपद्वयम् अपि अत्र सिद्धं भवत्येव। एवं किल। इति इमानि उदाहरणानि एतत् सूत्रगतानि सम्पन्नानि। कुटीशमी शुण्डाभ्योरः इति। अधुना अग्रिमं सूत्रम् अस्माभिः अत्र पठनीयं वर्तते। तच्च विद्यते एवं। कुत्वा डुपुच् इत्यस्ति। तत्र सूत्रे द्वे पदे स्तः। कुत्वाः इति एकं पदं भवति, डुपुच् इति च अपरं पदं भवति। तत्र कुतू इति शब्दः यः वर्तते ऊकारान्तः तस्य पञ्चमी विभक्तेः एकवचनं वर्तते। इदं यथा तत्र वध्वाः इति भवति तद्वत् कुत्वाः इति भवति। डुपच् इति च तत्र प्रथमान्तं भवति, तत्र ह्रस्वे इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। आम्, किं कथयति व्याख्याता पश्यामः। कुतुप इति मूले उक्तं खलु ह्रस्वा कुतुः कुतुपः, परन्तु ततः पूर्वं व्याख्याता कथयति कुतुशब्दात् डुपचि। अस्तु, सूत्रार्थः अस्माभिरेव द्रष्टव्यः आदौ। आभ्यां द्वाभ्यामपि तत्र साक्षात् उदाहरणमेव प्रस्तुतं वर्तते। यद्यपि उदाहरणं दृष्ट्वा सूत्रार्थः अपि स्पष्टः भवत्येव। प्रकृते यस्येति च इति अनुवर्तते। नैव क्षन्तव्यः, मया अन्यथा उक्तं। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते तु अनुवर्तन्ते एव, ह्रस्वे इत्यस्यापि अनुवर्तनं भवति इति। समीचीनं। ततः ह्रस्वार्थे विद्यमानः यः कुतु इति शब्दः अथवा कुतु इति प्रातिपदिकम् ऊकारान्तं, तस्मात् प्रातिपदिकात् तत्र डुपच् इति प्रत्ययः भवति। समीचीनम्। अतः अधुना कथयति व्याख्याता कुतुप इति। एवं किल। ह्रस्वा कुतूः
कुतुपः इति कथयति। कुतुप् शब्दात् डुपचि डित्वा टिलोपः। कुतु शब्दः नाम ऊकारान्तः अयं शब्दः भवति। चर्मणा निर्मितः लघुः स्यूतविशेषः भवति कुतूः, एवं खलु। अतः ह्रस्वा कुतूः कुतुपः इति भवति। तर्हि तत्र कुतु इत्यस्मात् डुपचि सति डुपचः उप इति अवशिष्यते। डकारस्य इति संज्ञा भवति, चकारस्यापि इति संज्ञा भवति। अतः उप इति अवशेषः भवति। ततः कुतु उप एवं किल। तदनन्तरं टेः लोपः भवति। डिति डुपचि परतः टेः इत्यनेन सूत्रेण कुत् उप कुतुप, ततः सुप्रत्ययः सस्य ऋत्विसर्गे सति कुतुपः इति रूपं सिद्धं भवति। समीचीनं। कथयति। तत्रापि कुटीरादिवत् स्त्रीत्वम् अपहाय पुंस्त्वम् एव इति। कुटीरः नाम तत्र कुटीशब्दात् रप्रत्ययः कृतः, तथापि तत्र पुल्लिङ्गे एव शब्दः सिद्धः। कः? कुटीरः, शमीरः, शुण्डारः इति सर्वेपि न रप्रत्ययान्तः स्त्रीलिङ्गे एव दृश्यन्ते। तर्हि कुटी यस्मात् शब्दात् अयं प्रत्ययः कृतः वर्तते तस्य एव शब्दस्य लिङ्गेन अत्र न स्थितं, परन्तु पुल्लिङ्गत्वेन अत्र रप्रत्ययान्तस्य व्यवहारः दृश्यते। कथयति। तत्र अमरकोशमपि प्रमाणयति, नाम अमरकोशं प्रमाणत्वेन अत्र स्वीकरोति इति भावः। कुतूः कृत्ति इति मूले पश्यन्तु। कुतूः कृत्ति स्नेहपात्रं ह्रस्वा सा कुतुपः पुमान् इत्यमरः। नाम अमरकोशे एवं रीत्या पुल्लिङ्गे अयं शब्दः दृश्यते। लिङ्गं च लोकात् अथवा कोशात्, कोशे अपि कुतः लोकात् एव। अतः कुतुः शब्दः स्त्रीलिङ्गे स्यान्नाम, परन्तु डुपच् प्रत्ययान्तस्तु तत्र पुल्लिङ्गे एव व्यवहर्तव्यः इति। नाम प्रकृतिवत् लिङ्गवचनं वचनं तु स्यात्, लिङ्गं न भवति। प्रकृतिवत् लिङ्गम् इह न भवति इति भावः। समीचीनम्। इति अयं विशेषः अस्मिन् सूत्रे अत्र भवति। अधुना तत्र अग्रिमं सूत्रं पठामः। अग्रे सूत्रं भवति कासु गोणीभ्यां ष्टरच् इति। सूत्रे द्वे पदे स्तः। कासु गोणीभ्याम् इत्येकं पदं भवति, ष्टरच् इति च अपरं पदं भवति। तत्र कासूश्च गोणी च कासु गोण्यौ ताभ्यां कासु गोणीभ्याम् इत्येवं विग्रहः कर्तव्यः। पञ्चमी विभक्तेः द्विवचनं च अत्र भवति। ष्टरच् इति प्रथमान्तं भवति। ततः कथयति अग्रे ह्रस्व इत्येव। ह्रस्वे इत्यस्य अनुवर्तनम् अत्र भवत्येव इति भावः। तर्हि सूत्रार्थः कः? प्रकृते ह्रस्वे इति अनुवर्तते, किञ्च तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते अपि अनुवर्तन्ते। अतः तत्र ह्रस्वार्थे विद्यमानः यः कासु इति शब्दः, किञ्च गोणी इति शब्दः यः वर्तते, ताभ्याम् उभाभ्यामपि ह्रस्वार्थे अर्थात् ह्रस्वार्थे गम्यमाने ष्टरच् इति प्रत्ययः भवति। स्वार्थे एव अयमपि प्रत्ययः। यतः स्वार्थिकप्रकरणं पठन्तः स्मः, अतः सर्वोऽपि प्रत्ययः प्रकृते स्वार्थिकः एव। कासूतरी इति उदाह्रियते।
कथयति, मूले आदौ कथयति आयुधविशेषः कासूः इति, नाम शस्त्रविशेषः भवति। स्त्रीलिङ्गे व्यवह्रियते ऊकारान्तत्वेन। कथयति षित्वात् ङीषिति भावः, नाम आदौ नाम अस्मात् कासु इत्यस्मात्, नाम विग्रहः कथं क्रियते, ह्रस्वा कासु इत्यस्मिन् अर्थे कासु इत्यस्मात् शब्दात् ष्टर्च् इति प्रत्ययः भवति। कासु ष्टर्च् केन, कासु गोणीभ्यां ष्टर्च् इत्यनेन। ष्टरचः तत्र तर इति अवशिष्यते, चकारस्य इति संज्ञा भवति, षकारोपि इति संज्ञकः लुप्यते, तर इति अवशिष्यते, अतः कासु तर। ततः व्याख्याता कथयति षित्वात् ङीषि इति भावः, नाम षिदन्तः अयं सम्पद्यते शब्दः, कुतः, ष्टरदन्तत्वात्, कुतः, यतः ष्टरच् षित् वर्तते, तत्र अनुबन्धः षकारः वर्तते इत्यतः। अतः षित्वात् प्रकृते ष्टरचि सति इदं रूपं सिद्धं भवति। नैव, ष्टरचि सति षित्वात् ङीषि सति कासूतरी इति रूपं सिद्धं भवति। कासूतर इ भत्वात् अलोपः, ततः तत्र सुप्रत्ययः आगच्छति, हल्ङ्यादिना तस्य सोर्लोपे सति कासूतरी इति रूपं सिद्धं भवति। ततः अग्रे कथयति कासुर्बुद्धे कुवाच्ये अस्त्रे इति नानार्थरत्नमालायां, नानार्थरत्नमालाकारः तस्य एवम् अर्थं कथयति। कासुर्बुद्धे कुवाच्ये अस्त्रे, नाम कुवाच्यः कश्चन अस्त्रविशेषः भवति, अस्त्रार्थे अपि नाम शस्त्रविशेषः अयं भवति इति भावः। अस्तु, कथयति एवं गोणीतरी इति कथयति। गोणीतरी इत्यपि उदाहरणं तत्र प्रदत्तमेव वर्तते खलु मूले, अतः तस्यापि उदाहरणस्य सिद्धिः अत्र अस्माभिः अवगन्तव्या। ह्रस्वा गोणी इति विग्रहः कर्तव्यः, ष्टरच् भवति, ष्टरचि सति षित्वात् ङीषि च सति षिद्गौरादिभ्यश्च इति यथा गतसु उदाहरणे साधितं तद्वत् अत्रापि गोणीतरी इति रूपं सिद्धं भवति। एवं किल। ततः गोणी इति स्यूतविशेषः एव भवति, किञ्चित् बृहत् भवति, तस्य नामान्तरं भवति। ह्रस्वा गोणी चेत् तत्र गोणीतरी इति वक्तुं शक्यते इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं वर्तते वत्सोक्षाश्वर्षभेभ्यश्च तनुत्वे इत्यस्ति। सूत्रे वत्सोक्षाश्वर्षभेभ्यः इति एकं पदं वर्तते, पञ्चम्यन्तं, पञ्चमी विभक्तेः बहुवचनान्तं। तनुत्वे इति सप्तम्यन्तं पदं भवति। विग्रहः कर्तव्यः प्रथमस्य पदस्य आदौ। वत्सश्च उक्षा च, उक्षन् शब्दः तत्र भवति। उक्षा च अश्वश्च ऋषभश्च, अश्वऋषभ अनयोः यण् जातः वर्तते सूत्रे, अश्वर्षभ। अश्वश्च ऋषभश्च वत्सोक्षाश्वर्षभाः, तेभ्यः वत्सोक्षाश्वर्षभेभ्यः इति प्रकृते इतरेतरयोगद्वन्द्वसमासः अस्ति इति अवगन्तव्यम्। कासुगोणीभ्यां ष्टर्च् इत्यस्मात् ष्टरच् इत्यनुवर्तते, तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च, एते च अधिकाराः अत्र लभ्यन्ते। सूत्रार्थः द्रष्टव्यः वर्तते। व्याख्याता कथयति पश्यन्तु। ह्रस्वः इति निवृत्तं
ह्रस्वस्य अनुवर्तनमत्र न भवति इति। वत्स उक्षन् अश्व ऋषभः एभ्यः वृत्तिभ्यः नाम तनुत्वार्थः अधुना अत्र आरब्धः वर्तते। अतः तनुत्वार्थारम्भसामर्थ्यात् अधुना ह्रस्वार्थः अत्र न सम्बध्यते तस्य बाधः भवति इति भावः, तस्य सम्बन्धः अत्र न भवति इति। समीचीनम्। तनुत्वमपि एकप्रकारकम् अल्पत्वमेव वर्तते, अथवा न्यूनत्वं तदेव कथयन्नस्ति अग्रे। सूत्रार्थः उक्तः खलु, वत्स उक्षन् अश्व ऋषभ एभ्यः तनुत्वविशिष्टवृत्तिभ्यः ष्टर्च् प्रत्ययः स्यात् इत्यर्थः। नाम एभ्यः ष्टर्च् इति प्रत्ययो भवति इति। तनुत्वं न्यूनत्वम् इत्युच्यते। उदाह्रियते वत्सतरः नाम एकमेकं सूत्रे पश्यन्तु कति शब्दाः पठिताः। वत्स उक्षन् अश्व ऋषभः, चत्वारः शब्दाः पठिताः। अतः चत्वारि अत्र उदाहरणानि सम्भवन्ति। क्रमशः उदाहरणं प्रदीयते। कथयति, आदौ तनुत्वम् इत्यस्य अर्थः बोधितः। अग्रे कथयति, वत्सः प्रथमवयाः, प्रथमं वयः यस्य सः प्रथमवयाः। वयसश्च प्रथमस्य तनुत्वम् उत्तरवयः प्राप्त्या ज्ञेयम्। तनुत्वं नाम न्यूनत्वम्। कश्चन वत्सः सः प्रथमवयाः, तर्हि वयसः प्रथमस्य तनुत्वं, वयसः तत्र प्रथमं यद् वर्तते अथवा प्रथमः भागविशेषः कश्चन वर्तते अथवा प्रथमं वयः यद् वर्तते तस्य तनुत्वम् अर्थात् न्यूनत्वम् उत्तरवयः प्राप्त्या ज्ञेयं। नाम अग्रिमं वयः यद् वर्तते, वयः नाम आयुः, अग्रिमं यद् वयः वर्तते तस्य प्राप्तिः अधुना जाता वर्तते अथवा तस्य आरम्भः अधुना जातः वर्तते। अतः उत्तरवयः प्राप्त्या तत्तनुत्वं तस्य वयसः ज्ञेयम्। एवं किल। तदाह द्वितीयं वयः प्राप्तः इति मूले पश्यन्तु। वत्सतरः इत्यस्य अर्थः उच्यमानः वर्तते, द्वितीयं वयः प्राप्तः। वत्सतरः इत्यस्य अयम् अर्थः। वस्तुतः अत्र विग्रहः कथं कर्तव्यः, तनुत्वं प्राप्तः वत्सः इति विग्रहः कर्तव्यः। वत्स इति प्रथमान्तात् वत्सोक्षाश्वर्षभेभ्यश्च तनुत्वे इत्यनेन सूत्रेण ष्टर्च प्रत्ययः भवति। वत्सतर, सम्यक्। तस्मात् सुप्रत्यये सति सस्यऋत्वविसर्गे च सति वत्सतरः इति रूपं तत्र सिद्धं भवति। एवं खलु। एवमेव उक्षतरः इत्युच्यते। कथयति, उक्षात् तरुणो बलिवर्दः इति। बलिवर्दः नाम वृषभविशेषः, परन्तु तरुणावस्थापन्नः। कथयति, तारुण्यस्य तनुत्वं तृतीयवयः प्राप्त्या ज्ञेयम् इति। वयसः तिस्रः अवस्थाः उच्यन्ते किल, बाल्यावस्था, यौवनावस्था अथवा वृद्धावस्था। केचन शैशवावस्था, बाल्यावस्था, यौवनावस्था, वृद्धावस्था इति चतुर्धा अपि कथयन्ति। स्त्रीप्रत्ययप्रकरणे च अस्माभिः वयसां विषये तत्र दृष्टं श्रुतम्। अस्तु। तर्हि उक्षतरः इति रूपं खलु साध्यते। कथं प्रकृते विग्रहः इति चेत्, तनुत्वं प्राप्तः उक्षा इति। उक्षन् इति शब्दात् ष्टर्च प्रत्ययः, तस्य तर इति अवशिष्यते, उक्षन्तर। न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः भवति, उक्षतर इति शब्दः सिद्धः भवति। एवं खलु। नाम
किमुक्तं तारुण्यस्य तनुत्वं नाम तारुण्यस्य न्यूनत्वं वर्तते तस्य ज्ञानं तृतीयवयः प्राप्त्या भवति। नाम इदानीं तारुण्यात् ऊर्ध्वं यदस्ति वयसः या स्थितिः वर्तते तां स्थितिम् अयं प्राप्तवान्, अतः तारुण्यावस्थायाः तनुत्वम् अर्थात् न्यूनत्वम् अधुना ज्ञायमानं वर्तते इति भावः। एवं किल। ततः तर्हि शब्दद्वयं तु प्रवृत्तं। तृतीयः शब्दः कः? नाम सूत्रे प्रथमः शब्दः अस्माभिः तत्र वत्स इति शब्दः दृष्टः, द्वितीयः उक्ष इति दृष्टः, इदानीं चतुर्थः अश्व इति द्रष्टव्यः। एवं खलु। चत्वारः न वत्स उक्ष अश्व ऋषभः पञ्चशब्दाः अत्र वर्तन्ते। मया पूर्वं चत्वारः इत्युक्तं खलु, न पञ्च सन्ति। तर्हि तृतीयः वर्तते अश्व, तस्य उदाहरणं दीयते अश्वतर इति। कथं विग्रहः? तनुत्वं प्राप्तः अश्वः सः अश्वतरः भवति। अत्रापि अश्वशब्दात् ष्टरचि अश्वतरशब्दः सिद्धः भवति। विभक्तिकार्ये कृते अश्वतरः इति पदं लभ्यते। अश्वतरशब्दात् स्वादिप्रत्ययेषु अश्वतरः इत्यादीनि रूपाणि लभ्यन्ते इति भावः। व्याख्याता कथयति कर्दभेन अश्वायाम् उत्पादितः अश्वतरः। नाम अत्र तनुत्वं कथं गच्छति, तनुत्वं कथं सम्भवति तदुच्यमानं वर्तते। गर्दभेन अश्वायाम् उत्पादितः यः भवति सः अश्वतरः इत्युच्यते। अग्रे कथयति अश्वतरत्वञ्च अश्वत्वापेक्षया न्यूनमेव इति। एवं किल। अतः ष्टरचः ष्टरचि सति एवमपि रूपाणि सम्भवन्ति इति। अश्वापेक्षया अश्वतरत्वं नाम यः तत्र अश्वायां गर्दभेन यः उत्पादितः सः तु गर्दभवत् दृश्यते खलु, अश्ववत् सः न भवति। एवं किल। अश्वतरत्वम् अश्वतरत्वं। गर्दभः अश्वसदृशः न भवितुमर्हति। तेन यः उत्पादितः सः सङ्करः अपि अश्ववत् न भवति, अश्वात् न्यूनः एव भवति। अतः अत्र तनुत्वं गम्यते। अतः अश्वतरशब्दः अत्र तनुत्वार्थे ष्टरचि सति सिद्ध्यति इति भावः। ऋषभतरः इति अग्रिमम् उदाहरणं, पञ्चमम् उदाहरणं। वत्स उक्ष अश्व ऋषभ चत्वारः एव खलु शब्दाः सन्ति। वत्स इति शब्दस्य उदाहरणं दृष्टम्, उक्षन् इति शब्दस्य दृष्टम्, अश्व इति अस्य दृष्टम्, अधुना ऋषभ। सत्यं सत्यं सत्यम्, अहमेव मध्ये मध्ये भ्रमं प्राप्नुवन् अस्मि। चत्वारः एव शब्दाः। क्षणमेकं। वत्स उक्ष अश्व वृषभ। सत्यम्, अस्तु। अन्तिममिदम् उदाहरणं समीचीनम्। अस्तु, किं कथयति? अश्वतरः इति नैव वृषभतरः इति। तर्हि अत्र विग्रहः कथम्? अत्रापि तदेव तनुत्वं प्राप्तः ऋषभः इति विग्रहः अत्र भवति। तर्हि ऋषभशब्दात् प्रकृते ष्टरचि सति ऋषभतर इति शब्दः सिद्धः भवति। व्याख्याता कथयति ऋषभो भारस्य वोढा तस्य तनुत्वं भारोद्वहने मन्दशक्तिता तद्वान् इत्यर्थः। एवं खलु। भारस्य वोढा भवति खलु। भारस्य वोढा एव भवेत् इत्यपि नास्ति, अन्यस्मिन् कर्मणि अपि सः योजयितुं शक्यते। तस्य तनुत्वं नाम न्यूनत्वं कस्य? वृषभस्य। भारोद्वहने मन्दशक्तिता नाम भारोद्वहनाय भारस्य उद्वहनं कर्तुं तस्य शक्तिः न्यूना वर्तते। अधिकं भारं सः उत्थाप्य गन्तुं न शक्नोति इति। तत्र तस्य मन्दशक्तिता वर्तते, शक्तिः मन्दा जायते इति।
तद्वान् नाम मन्दशक्तिमान् यः भवति सः वृषभतरः इत्युच्यते। वस्तुतः वृषभः भारस्य वोढः एव भवति, परन्तु भारवहने अपि यस्य शक्तिः न्यूना सः वृषभतरः इति उच्यते। ततः भवन्तः स्मरेयुः वत्सतरशब्दः पूर्वं पठितं प्रवत्सतरकम्बलवसना इत्यादि वार्तिकपठनसमये वत्सतरशब्दः पठितः आसीत्। अतः अर्थग्रहणम् इतः भवन्तः तत्र सङ्गमयितुं शक्नुवन्ति। अस्तु इति उदाहरणानि। अग्रे उच्यते ननु कृशः वत्सः वत्सतरः इति कुतः न? एवं किल, कृशः वत्सः वत्सतरः इत्युच्यताम्। इत्येवं रीत्या कुतो न उच्यते इत्यतः आह प्रवृत्तिनिमित्ततनुत्वे एव अयम् इति। एवं खलु। नाम वत्सादीनां प्रवृत्तिनिमित्तं यत् तनुत्वं वर्तते तस्मिन् एव अस्य सूत्रस्य प्रवर्तनं भवति इति भावः। नाम कस्यचित् कर्मणः प्रवृत्त्यर्थं यन्निमित्तं भवति तनुत्वादिकं तत्रैव अस्य प्रवृत्तिः भवति सूत्रस्य। कृशः वत्सः वत्सतरः इति न भवितुमर्हति। कुतः? कृशः वत्सः इति तु वत्से विद्यमानः कश्चन गुणः वर्तते, कृशत्वम्। एवं खलु। अतः तत्र अयं प्रयोगः न भवति। इति अत्र अवगन्तव्यम्। नाम गुणः अत्र न द्रष्टव्यः, प्रवृत्तिनिमित्तत्वम् अत्र द्रष्टव्यं। कस्मिन् कर्मणि तस्य प्रवृत्तिः अधिका अस्ति, न्यूना अस्ति इत्यादिकम्। अतः कृशः वत्सः वत्सतरः इति प्रयोगः न सम्भवति। एतच्च भाष्ये स्पष्टं, नाम इदं विवरणं भाष्ये उक्तं वर्तते इति भावः। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं भवति किञ्यत्तदो निर्धारणे द्वयोरेकस्य डतृच् इति। सूत्रे प्रथमं पदं भवति किञ्यत्तदः। तत्र हसि च इति कारणात् ओकारः श्रूयमाणः वर्तते। वस्तुतः किञ्यत्तदः इति पञ्चमी विभक्तेः एकवचनान्तं तत्र पदं भवति। निर्धारणे इति सप्तम्यन्तं पदं भवति। द्वितीयं यत् पदं वर्तते द्वयोः इति च सप्तम्यन्तमेव वर्तते। सप्तमी विभक्तेः द्विवचनान्तं रूपं भवति द्विशब्दस्य। एकस्य इति षष्ठ्यन्तं वर्तते। डतरच् इति प्रथमान्तं वर्तते। प्रथमस्य पदस्य अत्र विग्रहः ज्ञेयः। व्याख्याता कथयन्नस्ति, पश्यन्तु। किं यत् तद् येषां समाहारद्वन्द्वात् पञ्चमी, अर्थात् किञ्च यच्च तच्च। किञ्यत्तदः नैव, किञ्यत्तत् समाहारद्वन्द्वश्चेत् तस्मात् किञ्यत्तदः इति पञ्चमी। समाहारद्वन्द्वः च अत्र वक्तव्यः। मूले साक्षात् उदाहरणमेव दत्तं वर्तते। अस्माभिः सूत्रार्थः स्वयमत्र कार्यः वर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येते च अधिकाराः अत्र लभ्यन्ते। कथयति व्याख्याता द्वयोः एकस्य निर्धारणे गम्ये निर्धार्यमाणवाचिभ्यः। द्वयोः एकस्य निर्धारणं यदि कर्तव्यं भवति तर्हि निर्धार्यमाणवाचकाः शब्दाः वर्तन्ते। के ते? किमादयः
ते कति किं यत् तद् त्रयः वर्तन्ते किमादिभ्यः डतरच् स्यादित्यर्थः नाम डतरच् इति प्रत्ययो भवति इति सम्यक् उच्यते अनयोः कतरो वैष्णवः उदाहरणं दीयते तत्र विग्रहः अपि इत्थमेव अनयोः कतरः वैष्णवः इति किम् इत्यस्मात् शब्दात् डतरच प्रत्ययः भविष्यति किं डतरच डतरचः डतर अतर इति अवशिष्यते किम् अतर इत्यवस्थायां टेः इत्यनेन टेर्लोपः भवति क अतर कतर सुप्रत्ययः सस्यरुत्वे विसर्गे सति कतरः इति सिद्ध्यति नाम कश्चन एकत्र शैवोऽपि वर्तते वैष्णवोऽपि वर्तते परन्तु तयोः वैष्णवः कः इति प्रष्टुं डतरच प्रत्ययः भवति अनयोः कतरः वैष्णवः इति अस्य अर्थमपि कथयन्नस्ति व्याख्याता को वैष्णवः इत्यर्थः नाम वैष्णवः कः अनयोः मध्ये कथयति अत्र वैष्णवत्वगुणेन किं शब्दार्थः इदमर्थाभ्यां निर्धार्यते इदमर्थाभ्यां नाम इदमः कः अर्थः इदं शब्दः अस्ति क्व आदौ इदं द्रष्टव्यं विग्रहे अस्ति खलु अनयोः कतरः वैष्णवः इत्यत्र अनयोः इति कस्य शब्दस्य रूपं वर्तते इति चेत् इदम् इत्यस्य शब्दस्य रूपं वर्तते एवं खलु अतः प्रकृते इदमर्थाभ्यां नाम इदमः अर्थौ स्तः अत्र कौचन द्वौ जनौ ययोः एकः वैष्णवः वर्तते अपरः च शैवः वर्तते तदेव अत्र विवक्षितम् अत्र वैष्णवत्वगुणेन किं शब्दार्थः इदमर्थाभ्यां निर्धार्यते किं शब्दार्थः इदमर्थाभ्यां नाम इदमर्थौ यौ द्वौ वर्तेते तयोः मध्ये इदं निर्धारणं भवति इति भावः पङ्क्तेः कथयति अतः किं शब्दात् डतरचि डित्वा टिलोपे कतर इति भवति कथयति एवं यद् शब्दात् तत् शब्दात् डतरचि टिलोपे यतरः ततरः इति भवति मूले दत्तमेव यद् तद् आभ्यां डतरचि टिलोपः भवति उभयत्रापि अद् इत्यस्य लोपः भवति य अतर त अतर यतर ततर इति रूपद्वयम् इदमपि तत्र सिद्धं भवति सम्यक् अग्रे उच्यते निर्धारणवाचिभ्यः इति किं नाम तत्र प्रत्युदाहरणं पृच्छति परन्तु ततः पूर्वं मूले पश्यामः किं कथयति पश्यन्तु महाविभाषया कः यः सः एवं खलु नाम महाविभाषायाः अपि अधिकारः अत्र वर्तते का एषा महाविभाषा इति चेत् तत्र समर्थानां प्रथमाद्वा इत्यत्र विद्यमाना विभाषा या वा रूपेण श्रूयते तत्र तस्याः तु अत्रापि अनुवर्तनम् अस्ति एव अतः पक्षे अयं प्रत्ययः न भवत्यपि अतः पक्षे कः यः सः इत्येवं रीत्या इमानि अपि पदानि तत्र सम्भवन्ति निर्धारणाय अपि प्रयोक्तुं शक्यन्ते कः वैष्णवः अनयोः कः वैष्णवः इत्यपि वक्तुं शक्नुमः अनयोः कतरः वैष्णवः इत्यपि वक्तुं शक्नुमः एव समीचीनम् अधुना व्याख्यानं प्रति आगच्छन्तु कथयति निर्धार्यमाणवाचिभ्यः इति किम् नाम तत्र सूत्रार्थकरणसमये उक्तं खलु द्वयोः एकस्य निर्धारणे गम्ये निर्धार्यमाणवाचकेभ्यः किमादिभ्यः डतरच् स्यात् कथयति कयोः अन्यतरो देवदत्तः कयोः अन्यतरो देवदत्तः ययोः अन्यतरः तयोः अन्यतरः इत्यत्र किमादिभ्यः न भवति इति एवं खलु
नाम तत्र कयोः अन्यतरः देवदत्तः। प्रकृते अन्यतरशब्दः उक्तः वर्तते, पश्यन्तु। नाम अनयोः कतरः वैष्णवः इति, नाम अन्यतरः इति तत्र विवक्षा नास्ति, तत्र तु द्वयोः मध्ये कः वैष्णवः इत्येव विवक्षा वर्तते। अनयोः कतरः वैष्णवः, कयोः अन्यतरः देवदत्तः। नाम कौचन द्वौ स्तः, तत्र कश्चन देवदत्तः वर्तते इति निर्धारणम् अस्ति एव पूर्वमेव। परन्तु कयोः द्वयोः अन्यतरः देवदत्तः वर्तते इति अन्यतरस्य देवदत्तत्वस्य अथवा देवदत्तस्य निर्धारणे सति तत्र अयं प्रत्ययः न भवति। एवमेव ययोः अन्यतरः तयोः अन्यतरः एतस्मिन् अर्थे अपि प्रकृते किमादिभ्यः डतरच प्रत्ययः न भवति। नाम कयोः अन्यतरः देवदत्तः कतरः देवदत्तः इति न भवति, ययोः अन्यतरः देवदत्तः यतरः देवदत्तः इति न भवति, तयोः अन्यतरः देवदत्तः यतरः देवदत्तः ततरः देवदत्तः इत्यपि न भवति। आम्, द्वयोः अन्यतरत्वं नास्ति, सामान्येन निर्धारणं वर्तते। अनयोः कः देवदत्तः इति यदि वक्तव्यं तर्हि तत्र अयं डतरच प्रत्ययः भवितुम् अर्हति। अन्यतरस्य निर्धारणे तु डतरच प्रत्ययः न भवितुम् अर्हति। सूक्ष्मः एव भेदः अस्ति, अतः अत्र भ्रमं मा प्राप्नुवन्तु। मूले तु विषयः स्पष्टः अस्ति एव। समीचीनम् इति कश्चन विशेषः अत्र भवति। अग्रे कथयति। अस्मिन् सूत्रे तावानेव विशेषः। सूत्रमस्ति अग्रे, वा बहूनां जातिपरिप्रश्ने डतमच् इति। वा इति अव्ययं भवति, बहूनाम् इति षष्ठ्यन्तं पदं भवति, षष्ठीविभक्तेः बहुवचनान्तं भवति। जातिपरिप्रश्ने इति सप्तम्यन्तं पदं भवति, डतमच् इति प्रथमान्तं भवति। वा इति अव्ययं तदुक्तमेव, तत्र विग्रहः द्रष्टव्यः अधुना। सत्यं जातिपरिप्रश्ने एवं खलु, जातेः परिप्रश्नः जातिपरिप्रश्नः, तस्मिन् जातिपरिप्रश्ने इति स्यात्, द्रष्टव्यं, पश्यामः। अस्तु, प्रकृते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति अनुवर्तते। सम्यक्। अन्यः सूत्रार्थः सूत्रे एव विद्यते। गतसूत्रात् अत्र प्रायः निर्धारणस्य तु अर्थः अस्ति वा इति द्रष्टव्यं, पश्यामः। प्रकृतजातिपरिप्रश्नार्थः वर्तते, किं कथयति व्याख्याता इति द्रक्ष्यामः। ततः पूर्वं प्रकृते सूत्रस्य अर्थः नाम बहूनां, बहवः यत्र सन्ति, बहुषु एकस्य निर्धारणं यदि कर्तव्यं तर्हि डतमच् प्रत्ययः भवति। आम्, गतसूत्रात् निर्धारणार्थः निर्धारणपदं स्वीकर्तुं शक्यते। आम्, व्याख्याता अपि स्वयं तत्र कथयन्नेव अस्ति। किञ्यत्तदः इति निर्धारणे इति एकस्य इति चानुवर्तते। एतावन्तः विषयाः अत्र अनुवर्तन्ते। नाम गतसूत्रस्य नितान्तम् अत्र सम्बन्धः वर्तते। एवम् एकस्य इति चानुवर्तते। 92तमं सूत्रं वर्तते किञ्यतो निर्धारणे, इदं तु 93तमं वर्तते। निश्चयेन एकस्य प्राचाम्, परन्तु तत्तु 94तमं सूत्रं वर्तते। अतः एकस्य इत्यस्य अनुवर्तनं कुतः स्वीक्रियते? एकस्य इत्यनुवर्तते इति खलु उच्यते। न,
एकाच्च प्राचाम् इति तु अग्रे अस्ति। तस्मिन्नेव सूत्रे एकस्य वर्तते खलु, किं यत्ततोर्निर्धारणे द्वयोः एकस्य, अतः ततः एव अनुवर्तते। बहूनाम् इति निर्धारणे षष्ठी, समीचीनं। यतश्च निर्धारणम् इति वयं पूर्वं पठितवन्तः स्मः। अस्तु, तदाह नाम सूत्रार्थं कथयति। किं कथयति? बहूनां मध्ये निर्धारणे डतमज्वा स्यात् इति। बहवः यत्र भवन्ति तत्र कस्यचिदेकस्य निर्धारणं कर्तव्यं यदि, तर्हि डतमच् इति प्रत्ययो भवति इति भावः। कतमः, यतमः, ततमः इत्यादीनि उदाहरणानि अग्रे पठिष्यन्ते। ततः पूर्वमत्र केचन विचाराः सन्ति उच्यमानाः। किं कथयति पश्यामः। मध्ये इत्यनन्तरम् एकस्य इति शेषः, नाम बहूनां मध्ये, तदनन्तरम् एकस्य इत्यपि तत्र योजनीयम् इति भावः। ततः कथयति जातिपरिप्रश्ने गम्ये इत्यपि बोध्यं, नाम जातिपरिप्रश्नार्थः तत्र गम्यमानः स्यात् इत्यपि तत्र अर्थः अवगम्यमानः स्यात्। कथयति जातिश्च परिप्रश्नश्च इति। मया पूर्वं जातेः परिप्रश्नः इत्युक्तं, तथा न। जातिश्च परिप्रश्नश्च इति समाहारद्वन्द्वः भवति तत्र। जातिपरिप्रश्नं तस्मिन् जातिपरिप्रश्ने, नाम पृथक् पृथक् विषयद्वयं तत्र उक्तं वर्तते। जातिः परिप्रश्नञ्च। कथयति जातौ परिप्रश्ने च गम्ये इत्यर्थः, नाम इति अपि तत्र सूत्रार्थे योजनीयम् इति भावः। कथयति तत्र जातौ इति किं यत्तदां सर्वेषां विशेषणम्, एवं खलु। नाम जातौ इत्यस्य किं यत् तद् इति एतैः सर्वैः सह सम्बन्धः वर्तते। परिप्रश्नग्रहणं तु किमः एव विशेषणं। परिप्रश्नः तु किम् इत्यनेन सह एव युज्यते, यतः प्रश्नार्थः किम् इत्यस्य एव विषयः, किम् इति शब्दस्य एव विषयः प्रश्नः। अतः कथयति तच्च क्षेपार्थकस्य किमः निवृत्त्यर्थम्। नाम परिप्रश्नग्रहणमत्र कृतं वर्तते। तत्र क्षेपार्थकः अपि भवति खलु, किं शब्दः, तस्य निवृत्तिः भवतु। परिप्रश्नार्थः एव अत्र गृहीतः भवतु, तदर्थं तस्य ग्रहणमत्र कृतं वर्तते। नाम परिप्रश्नशब्दस्य ग्रहणं कृतं वर्तते। ततः कथयति यत्तदोस्तु परिप्रश्नग्रहणं न विशेषणं। यद् अपि च तद्, अनयोः परिप्रश्नग्रहणं विशेषणं न भवति। कुतः? असम्भवात् इति वृत्तौ स्पष्टं। वृत्तिग्रन्थे उक्तं वर्तते, नाम असम्भवात्, नाम सम्भवे एव नास्ति। तथा तत्र ताभ्यां परिप्रश्नार्थः न युज्यते। कथयति अत्र वार्तिकं किमादिनां द्विबह्वर्थे प्रत्ययविधानात् उपाध्यानर्थक्यं। भाष्ये इदं वार्तिकं पठितं वर्तते। किमादिनां द्विबह्वर्थे, किमादयः अत्र ये परिगणिताः, ये अनुवृत्त्या लभ्यन्ते, द्व्यर्थे बह्वर्थे च प्रत्ययविधानात्, प्रत्ययविधानमत्र कृतं वर्तते। किं डतमच् इति। उपाध्यानर्थक्यं, नाम उपाधेः आनर्थक्यं भवति इति। तर्हि उपाधिः नाम का, तदग्रे विवरणं क्रियमाणम् अस्ति। कथयति इति पूर्वसूत्रे द्वयोः इति, अत्र सूत्रे जातिपरिप्रश्ने इति च न कर्तव्ये इति भावः इति कैयटः। नाम तस्य वार्तिकस्य अयम् अभिप्रायः वर्तते। उपाध्यानर्थक्यं नाम तस्य विवरणं तत्र कैयटेन इत्थं कृतं वर्तते। नाम पूर्वसूत्रे द्वयोः इति पदम्, अत्र च सूत्रे जातिपरिप्रश्ने इति च पदं न कर्तव्यं, व्यर्थं। तदाह जातिपरिप्रश्ने इति प्रत्याख्यातम् आकरे इति। नाम जातिपरिप्रश्ने इति आकरे, नाम महाभाष्यग्रन्थे प्रत्याख्यातं वर्तते, अस्य प्रत्याख्यानं कृतं वर्तते। समीचीनम्। अस्मिन् विषये अग्रे इतोपि किञ्चित् श्रोतव्यं वर्तते, पठनीयं वर्तते। तद् अग्रिमे पाठे वयं पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। अत्रैव वयं मङ्गलं कुर्मः।
मुनित्रयीन् नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु प्रागिवीयप्रकरणस्यास्य अयं तत्र 15 पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।